ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। धवलवपुषमिन्दोर्मण्डले सन्निविष्टं भुजगवलयहारं भस्मदिग्धाङ्गमीशं मृगयपरशुपाणिं चारुचन्द्रार्थमौलिं हृदयकमलमध्ये सन्ततं चिन्तयामि। आपातालनभस्थलान्तभुवनब्रह्माण्डमाविस्फुरद् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकान् जपन् ध्यायेदीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम्। ईङ्कारह्रीङ्काररहस्ययुक्त श्रीङ्कारगूढार्थमहाविभूत्या ओङ्कारमर्म प्रतिपादिनिभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। आराधयामि मणिसन्निभम् आत्मलिङ्गं मायापुरी हृदयपङ्कजसन्निविष्टम् श्रद्धानदी विमलचित्तजलाभिषेकैः नित्यं समाधिकुसुमैर्न पुनर्भवायैः। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। लौहित्यनिर्जितजपा कुसुमानुरागां पाशाङ्कुशौ धनुरिषूनपि धारयन्तीं ताम्रेक्षणाम् अरुणमाल्यविशेषभूषां ताम्बूलपूरितमुखीं त्रिपुरां नमामि। समानीतः पद्भ्यां मणिमुकुरताम् अम्बरमणिः भयादास्यादन्तः स्तिमितकिरणश्रेणिमसृणः ददाति त्वद्वक्त्र प्रतिफलनम् अश्रान्तविकचं निरातङ्कं चन्द्रान् निजहृदयपङ्केरुहमिव समुद्भूतस्थूल स्तनभरम् उरश्चारुहसितं कटाक्षे कन्दर्पाः कतिचन कदम्बद्युतिवपुः हरस्य त्वद्भ्रान्तिं मनसि जनयन्ति स्म विमलाः भवत्या ये भक्ताः परिणतिरमीषाम् इयम् उमे। निधे नित्यस्मेरे निरवधि गुणे नीतिनिपुणे निराघातज्ञाने नियमपरचित्तैकनिलये नियत्या निर्मुक्ते निखिलनिगमान्तस्तुतपदे निरातङ्के नित्ये निगमय ममापि स्तुतिमिमाम्। बिन्दुत्रिकोणवसुकोणदशारयुग्मं मन्वस्त्रनागदलषोडशपत्रयुक्तं वृत्तत्रयं च धरणी सदनत्रयं च श्रीचक्रमेतदुदितं परदेवतायाः। गौरीं सुवर्णवर्णाभां स्वर्णसुन्दरीं शुभवल्लभां वकारीकारी चारुभ्रमरी मुखरी करोति दुरितं गौरीं चरणपङ्कजम्। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्राञ्चितं नानालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रीन् हलं खट्वाङ्गं फणिभूरुहौ च दधतं सर्वारिगर्वापहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्।
ॐ नमो भगवते वासुदेवाय धन्वन्तरये अमृतकलशहस्ताय सर्वामय विनाशनाय त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः। ॐ कार्तवीर्यार्जुनो नमः राजा बाहो सहस्रवान् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। अनायासेन मरणं विना दैन्येन जीवनं देहि मे कृपया शम्भो त्वयि भक्तिम् अचञ्चलम्। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका पुरी द्वारवती चैव सप्तैते मोक्षदायिकाः। अहल्या द्रौपदी कुन्ती तारा मन्दोदरी तथा पञ्चकन्याः स्मरेन्नित्यं महापातकनाशनम्। मद्वयं भद्वयं चैव भ्रत्रयं वचतुष्टयम् अनापलिङ्गकूस्कानि पुराणानि पृथक् पृथक्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। जरत्कारुर्जगद्गौरी मानसा सिद्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रिया अस्थिकमाता विषहरेति च महाज्ञानयुता चैव सा देवी विश्वपूजिता। द्वादशैतानि नामानि पूजाकाले च यः पठेत् तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च। नागभीते च सैने नागग्रस्ते च मन्दिरे नागक्षते नागदुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः। नित्यं पठेद्यस्तं दृष्ट्वा नागवर्गः पलायते। दशलक्षजपेनैव स्तोत्रसिद्धिर्भवेन्नृणां स्तोत्रं सिद्धिं भवेद्यस्य सविषं भोक्तुम् ईश्वरः। नागौघं भूषणं कृत्वा स भवेन्नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः। इति श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे पञ्चचत्वारिंशोऽध्याये श्रीमानसादेवी द्वादशनामस्तोत्रम्। यत्त्वगस्थिगतं पापं देहे तिष्ठति मामके प्रासनं पञ्चगव्यस्य दहत्याग्निरिव इन्धनम्। ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तौ पचाम्यन्नं चतुर्विधम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णम् उदच्यते पूर्णस्य पूर्णम् आदाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ निधनपतये नमः। ॐ निधनपतान्तिकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ हिरण्याय नमः। ॐ हिरण्यलिङ्गाय नमः। ॐ सुवर्णाय नमः। ॐ सुवर्णलिङ्गाय नमः। ॐ दिव्याय नमः। ॐ दिव्यलिङ्गाय नमः। ॐ भवाय नमः। ॐ भवलिङ्गाय नमः। ॐ सर्वाय नमः। ॐ सर्वलिङ्गाय नमः। ॐ शिवाय नमः। ॐ शिवलिङ्गाय नमः। ॐ ज्वलाय नमः। ॐ ज्वललिङ्गाय नमः। ॐ आत्माय नमः। ॐ आत्मलिङ्गाय नमः। ॐ परमाय नमः। ॐ परमलिङ्गाय नमः।
एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् उमाकान्ताय कान्ताय कामितार्थप्रदायिने श्रीगिरीशाय देवाय मलिनाथाय मङ्गलम् श्रवणं कीर्तनं विष्णोर्स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इति नवविधभक्ति